आरंभं कुर्मः स्वामीजी। गतपर्याये वयं तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः इति प्रणिपातेन कथं ज्ञातव्यम् अर्थात शुश्रूषा द्वारा सेवा द्वारा इत्यादिभिः अनन्तरं सेवया तदपि अभवत् प्रणामः सेवया इति द्विधा इदानीं परिप्रश्नेन तद्विद्धि परिप्रश्नेन अर्थात तद् आत्मज्ञानं परमात्मज्ञानं परिप्रश्नेन विद्धि तदर्थम् अत्र विषयास्ति ब्रह्मैकाक्षरमर्थ्यताम्। द्वितीये श्लोके 15 तमं साधनमस्ति ब्रह्मैकाक्षरमर्थ्यताम् अर्थात एकम अक्षरम ब्रह्म ब्रह्म एकम अक्षरम अत्र एकम अक्षरम ब्रह्म इति पदे तु अक्षरत्रयम् अस्ति अतः एकम अक्षरम इति कथम उक्तम् इति प्रश्नः न स्यात् यतः ब्रह्म अक्षरम इति ब्रह्म शब्दस्यैव विशेषणम् अस्ति। ब्रह्म कीदृशं ब्रह्म अक्षरं ब्रह्म अर्थात नास्ति क्षरम यस्य तदक्षरम यस्य क्षरणं कदापि क्षयः कदापि न संभवति तदेव अस्ति अक्षरम अक्षरं ब्रह्म अक्षरं ब्रह्म अर्थ्यतां प्रार्थ्यताम् इत्यर्थः। तात्पर्यं किमस्ति आचार्याणां पुरतः यदा वयं गच्छामः तत्र गत्वा तेषां समीपं गत्वा किं प्रष्टव्यं भवान् कथमस्ति भवतः स्वास्थ्यं कथमस्ति एतादृशाः प्रश्नाः तु सन्यासिनां कृते कदापि प्रष्टव्याः न भवन्ति। यदि आचार्यः सन्यासी अपि नास्ति तदानीमपि तस्य समीपं गत्वा सन्यासी चेत् कथमस्ति स्वास्थ्यं कथमस्ति भवतः आरोग्यम् एतादृश प्रश्नाः सन्यासिनां कृते न भवन्ति यतः तेषां शरीरे किमपि अस्ति चेत् अपि शरीरेण सह तेषां सम्बन्धः एव नास्ति अतः तद्विषये प्रश्नः एव अनुचितः। परं सर्वेपि आचार्याः सन्यासिनः भवेयुः इति आवश्यकं नास्ति। केचन आचार्याः तथापि भवितुम् अर्हन्ति ये सन्यासिनः न सन्ति परं ज्ञानिनः सन्ति ब्रह्मनिष्ठाः सन्ति श्रोत्रियाः सन्ति तेपि आचार्याः तेषां समीपं गत्वा अपि सांसारिक प्रश्नाः न प्रष्टव्याः सन्ति संसार विषये प्रश्नाः न आवश्यकाः तत्र गत्वा अपि प्रश्नाः एवं न करणीयाः भवान् कथम् अस्ति का वार्ता अस्ति किं प्रचलति कदा आरभ्य भवान् पाठयति भवान् कुत्र पठितवान् अथवा राज्यस्य देशस्य वा जगतः अन्य विषये प्रश्नाः न आवश्यकाः। तत्र गत्वा किमपि प्रष्टव्यं चेत् आत्मनः मोक्षाय के उपायाः सन्ति तेषां विषये एव प्रश्नाः आवश्यकाः भवन्ति। अतः उच्यते तत्र किं प्रष्टव्यमिति मुण्डकोपनिषत् अस्ति तस्याः उपनिषदः उदाहरणमस्ति प्रथममन्त्रः एव कस्मिन्नु भगवो विज्ञाते सर्वमिदं विज्ञातं भवतीति प्रश्नः अस्ति। हे भगवः हे भगवन् कस्मिन्नु विज्ञाते इदं सर्वं विज्ञातं भवति इदं तया दृश्यमानं जगत् जगति यत् किमपि ज्ञेयं दृश्यते ज्ञातव्यं यत् किमपि अस्ति तत्सर्वम् एकैकम् अवगन्तुं गच्छामः तदपेक्षया मया श्रुतमस्ति यत् किमपि एकं तत्त्वमस्ति तत् तत्त्वं यदि ज्ञातं
तर्हि तस्मिन् ज्ञाते सति जगतः सर्वेपि पदार्थाः यत्किमपि ज्ञेयत्वेन दृश्यमानं जगतस्ति तत् सर्वं स्वयमेव ज्ञायते। अतः तत् किमस्ति इति उपदिशतु इति धिया प्रश्नं पृच्छति। कस्मिन्नु भगवो विज्ञाते सर्वमिदं विज्ञातं भवति स्म भवति। तदानीं तस्य उत्तरम् आचार्यः तत्र ददाति। अस्तु, किं ज्ञातव्यं? प्रश्नः सः अस्ति, कस्मिन्नु भगवो विज्ञाते इति प्रश्नः भवतु, परन्तु किं ज्ञातव्यं भवति जीवने? अतः मया गतपर्याये उक्तमासीत् अखण्डानन्द स्वामिनाम् अनुभवः। तत्र उडिया बाबाजी समीपं गत्वा अहं प्रश्नं करिष्यामि वेदांत विषये, जगतः उत्पत्तिः कथम् अभवत्। तदानीम् आचार्यः वदिष्यति जगतः उत्पत्तिः आत्मनः अभवत्, यत् सत् तत्त्वमस्ति तस्मात् अभवत्। एवं किमपि किमपि उत्तरं सः दास्यति। तदा अहं पुनः प्रश्नं प्रक्ष्यामि, आत्मा तु निर्गुणः अक्रियः अस्ति, तस्मात् कथं जगतः सगुणात्मकस्य जगतः उत्पत्तिः कथं भवितुमर्हति? एवं प्रश्नस्य अनन्तरं पुनः एवम् उत्तरं वदति चेत् एवं प्रश्नं करिष्यामि इति विचिन्त्य गतवान्। परन्तु तस्मिन् समये प्रथमे प्रश्ने एव उडिया बाबाजी वदति, हे पुत्र, प्रश्नः जगतः उत्पत्ति विषये न आवश्यकः, प्रश्नः कथं मोक्षः भवेत् इति कर्तव्यः, मुक्ति उपायः प्रष्टव्यः। जगत् विषये ज्ञात्वा मोक्षः न संभवति, मुक्तिः न संभवति। तात्पर्यं किमस्ति? अस्माभिः किं ज्ञातव्यं? ज्ञातव्यम् एतदेव अस्ति, यत्किमपि दृश्यमानं जगत् अस्ति, एतद् दृश्यमानं जगत् कुतः आगतं, कस्मात् आगतं, कस्मिन् तिष्ठति, पुनः कुत्र गच्छति, एतस्य कर्ता कः अस्ति। यदि कर्ता कः अस्ति इति ज्ञातं चेत् सः कीदृशः, केन उपायेन करोति, मेटेरियल कुतः आनयति। एकं भवनं निर्मातव्यं चेत् निर्माता भवति स्वामी, स्वामी कमपि आदिशति, सः निर्माणं करोति, सः एकः अपरः निर्माता। पुनः यः निर्माणं करोति सः निर्माणं कर्तुं लेबर सेवकान् आनयति, एक्सपर्ट्स आनयन्ति। अतः ते सर्वे मिलित्वा निर्माणं कुर्वन्ति। तेषां कृते वस्तूनि आवश्यकानि, लौहः, इष्टिकाः, वज्रचूर्णं, बहुविध पदार्थस्य आवश्यकता भवति, तत्सर्वं मेटेरियल आनयति। एवं ईश्वरः जगतः निर्माणाय यदि ईश्वरः अस्ति तर्हि कः सः, कुतः एतत् सर्वं मेटेरियल आनयति? तदा तत्र उच्यते ईश्वरः स्वयमेव जगतः अभिन्न निमित्त उपादान कारणमस्ति। यथा कुंभकारः घटं निर्माति, तदा घट निर्माणस्य निर्माता कुंभकारः अस्ति, परन्तु घटस्य निर्मितिः मृत्तिका द्वारा भवति। अतः तत्र कारणद्वयमस्ति। एकं चेतनत्वेन कुंभकारः, द्वितीयं मृद्। अतः मृद् अस्ति उपादान कारणं, कुंभकारः अस्ति तस्य निर्माता, अतः निमित्त कारणं। निमित्त कारणम् उपादान कारणं द्वयं पृथक् पृथक् भवति। गृहस्य निर्माणे अपि तथैव अस्ति। निमित्त कारणानि सन्ति कानिचन, कानिचन उपादान कारणानि सन्ति, गृह निर्माणम्। एवं जगतः विषये यदि निमित्त कारणम् ईश्वरः अस्ति, उपादान कारणं किमपि अन्यदस्ति, मेटेरियल कुतश्चित् अन्यस्मात् स्थानात् आनयति, तर्हि ईश्वरं विहाय कश्चन अन्यः अपि ईश्वरः अस्ति, महा ईश्वरः।
पुनः सः मेटेरियल् आनयति, तस्य समीपे तु सर्वविधं मेटेरियल् न भवति। वयम् आपणं गत्वा कुतश्चित् इष्टिकाः आनयामः, कुतश्चित् वज्रचूर्णम् आनयामः, कुतश्चित् लौहादिकम् आनयामः, भिन्न भिन्न स्थानेभ्यः मेटेरियल्स् आगच्छन्ति। तर्हि ईश्वरस्य कृते अपि एतत् सर्वम् उपादान कारणानि यानि सन्ति, भिन्न भिन्न स्थानेभ्यः कोऽपि अन्यः तस्य, अतः तथा चेत् अनवस्था भवति। शास्त्रेषु ब्रह्म एकम् एव उच्यते, ईश्वरः एकः एव अस्ति, सर्वशक्तिमान् अस्ति। एवं चेत् तस्य पर्यायत्वेन ज्ञायते यत् ईश्वरः स्वयमेव उपादान कारणमपि अस्ति, ईश्वरः स्वयमेव निमित्त कारणमपि अस्ति। कथम एवं भवितुमर्हति? तदा उपनिषत्सु उदाहरणानि अपि आगच्छन्ति। यथोर्णनाभिसृजते गृह्णते च, अर्थात यथा ऊर्णनाभः, ऊर्णनाभः इत्युक्ते किं वदामः, आङ्ग्लभाषायां न स्मर्यते, यः तन्तु निष्कासनं करोति, तन्तु द्वारा जाल निर्माणं करोति, सत्यम्। अतः सः ऊर्णनाभः, ऊर्णनाभः यदा तन्तु निष्कासनं करोति, मेटेरियल् जाल निर्माणाय, कुतः निष्कासयति? स्वस्मात् एव निष्कासयति। जाल निर्माणं कः करोति? सः ऊर्णनाभः स्वयं करोति। अतः ऊर्णनाभः स्वस्मात् मेटेरियल् निष्कासयति, उपादान कारणं स्वयमेव निर्माणं करोति। एवं यदा सः नैच्छति तदा तन्तुं स्वात्मनि स्वयमेव प्रतिस्वीकरोति। अतः यथा ऊर्णनाभः एवं बहूनि उदाहरणानि उपनिषत्सु दीयन्ते। अर्थात चेतनः अचेतनस्य जगतः उत्पत्तिं कर्तुं शक्नोति, अचेतनात् चेतनस्यापि उत्पत्तिः भवति। यथा पृथ्वी अचेतनम्, तस्मात् वृक्षादयः चेतनाः, अचेतनात् चेतनस्य उत्पत्तिः, चेतनात् अचेतनस्य उत्पत्तिः, एवं सर्वविधम् उदाहरणम् उपनिषत्सु दीयन्ते। तात्पर्यं किमस्ति? अस्तु, एतत् जगत् अस्ति, दृश्यते यतः अस्ति, कुतः आगतमिति प्रश्नः, परन्तु यदा प्रलयः भवति तदा सम्पूर्णं जगत् कुत्र गच्छति? वयम् एकं गृहं त्रोटयामः पुरातनं, तदा कियत् सर्वं तत्र भवति, तत्सर्वं दूरे कुत्रचित् स्थापयितुमपि एकं स्थानम् आवश्यकं। ये सम्पूर्ण सृष्टिः, सम्पूर्णं जगत् कुत्र गच्छति, कुत्र गत्वा तिष्ठति इति प्रश्नः भवति। अतः सः तस्मिन् परमात्मनि एव। तदर्थम् अपि मन्त्रः अस्ति, यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्त्यविषं विशन्तीति तद्विजिज्ञासस्व तद्ब्रह्मेति। तैत्तरीयके उक्तमस्ति, यतः इमानि भूतानि जायन्ते, यतः इत्युक्ते यस्मात् ब्रह्मणः एव जायन्ते, येन जातानि जीवन्ति, जातानि सर्वाणि भूतानि येन जीवन्ति, यद्वारा अर्थात ब्रह्मद्वारा एव, तस्मिन् ब्रह्मणि एव तिष्ठन्ति। पुनः यदा सृष्टेः समाप्तिः भवति तदा कुत्र प्रविशन्ति? तदा तस्मिन् ब्रह्मणि एव संविशन्ति इति। अतः यस्मात् एतत् जगत् आगच्छति, इदानीं दृश्यमानं जगत् यस्मिन् तिष्ठति, पुनः सृष्टि समाप्ति समये एतत् जगत् यस्मिन् पुनः प्रविशति, तत् ब्रह्म एव अस्ति, तद् विजिज्ञासस्व। अतः भगवान् वेदव्यासः ब्रह्मसूत्रे द्वितीयं सूत्रम् एतदेव द्वितीयेन सूत्रेण एतदेव निर्दिशति। द्वितीयं सूत्रमस्ति जन्माद्यस्य यतः, अर्थात जन्मादिः। जन्मादिः इत्युक्ते जन्म स्थितिः लयम्, आदिपदेन अन्यत् पदद्वयं स्वीकरणीयं, जन्म स्थितिः लयम्, एतत् त्रयमपि।
अस्य अस्य इत्युक्ते जगतः अस्य जगतः जन्मादिः यतः यस्मात् तदेव ब्रह्म तद् विजिज्ञासस्व इत्यर्थः। अर्थात् ज्ञातव्यं तदेव अस्ति। जगति बहवः पदार्थाः सन्ति, तेषां विषये कदाचित् व्यवहारनिमित्तं किञ्चित् ज्ञातव्यमस्ति, वयं जानीमः भवतु, परन्तु मोक्षार्थं यदि किमपि ज्ञातव्यमस्ति तर्हि जगतः पदार्थाः ये सन्ति ते मोक्षं दातुं न शक्नुवन्ति, तदर्थं ब्रह्मज्ञानमेव आवश्यकम् अस्ति। अस्तु, किं प्राप्तव्यं तस्मिन् विषये अपि अस्ति। याज्ञवल्क्यस्य उदाहरणम् अस्ति। याज्ञवल्क्यः यदा चतुर्थे पर्याये चतुर्थमाश्रमं प्रति प्रवेशसमये संपत्तेः विभाजनं करोति। संपत्तेः यदा विभाजनं करोति तदा पत्नीद्वयं द्वयोः कृते विभागं करोति। तत्र ज्येष्ठा पत्नी अस्ति मैत्रेयी, अनन्तरं कनिष्ठा पत्नी कात्यायनी। कात्यायन्याः इतोपि संसारे रुचिः अस्ति, सुखवैभवं प्राप्तुम्, अतः तस्याः मनसि प्रश्नः न उद्भवति, परन्तु मैत्रेय्याः मनसि प्रश्नः उद्भवति। सा पृच्छति यत् तादृशं किमस्ति यन्निमित्तं भवान् सर्वं सुखं वैभवं सम्पत्तिः त्यक्त्वा भवान् गच्छन् अस्ति इति। तदा याज्ञवल्क्यः वदति तद्यद् अमृतत्वमस्ति तस्य पुरतः अन्याः कापि काश्चनपि सम्पत्तयः न सन्ति। अर्थात् मुख्या सम्पत्तिः तु आत्मनः आत्मज्ञानमेव अस्ति, तदेव मुख्य सम्पत्तिः अस्ति। तदानीं सा वदति यदि सा एव मुख्य सम्पत्तिः अस्ति, तेनेव अमृतत्वं, तदेव अमृतत्वम् अस्ति, तेनेव अमरणधर्मत्वं प्राप्तुं शक्यते, तर्हि सम्पत्तिः स्वीकृत्य अहं किं करिष्यामि? अतः तस्याः एव वचनमस्ति येनाहम् अमृता न स्याम् तेनाहं किं कुर्याम्। येन अहं स्वयमेव अमृता न भविष्यामि तत् स्वीकृत्य किं करिष्यामि? अर्थात मम अपि न आवश्यकं, संपत्ति न आवश्यकी, कृपया उपदिशतु। तदा एव याज्ञवल्क्यः उपदेशस्य आरम्भं करोति। आत्मावारे मैत्रेयी द्रष्टव्यः, श्रोतव्यः, मन्तव्यः, निदिध्यासितव्यः इति। अर्थात उपदेशस्य आरम्भं करोति। एवं एतदर्थम् अग्रिमं सोपानम् उच्यते श्रुतिशिरोवाक्यं समाकर्ण्यताम्। द्वितीयस्य श्लोकस्य अन्तिमं सोपानम् अस्ति। तो श्रुतिशिरः वाक्यम्। इदानीं यावत् शक्यम्, इदानीं स्क्रीन् नास्ति, अत्र शेर् आवश्यकता नास्ति, अहं वदामि, अतः अधिकाधिकं भवन्तः स्वस्य वीडियो ऑन कर्तुं शक्नुवन्ति, तेन मम द्रष्टुं वक्तुम् अनुकूलता भवति। यावत् अधिकं पश्यामि चेत् वक्तुं मम किञ्चित् अधिक उत्साहः भवति। ध्यानेन शृण्वन्ति इति ज्ञायते खलु। अतः श्रुतिशिरो वाक्यं समाकर्ण्यताम्। द्वितीयस्य श्लोकस्य अन्तिम साधना अस्ति। श्रुति, श्रुतिः इत्युक्ते वेदः। श्रुतेः शिरः, शिरः इत्युक्ते उत्तमाङ्गः। यथा शरीरस्य उत्तमः अङ्गः शिरभागः भवति, तथैव श्रुतिशिरः अर्थात् वेदानाम् उत्तमाङ्गः उत्तमभागः। वेदानाम् उत्तमाङ्गः उत्तमभागः किम् इत्युक्ते वेदान्तम्, उपनिषत्। यतः वेदेषु भागत्रयं क्रियते, कर्मकांड विभागः, उपासनाकांड विभागः, ज्ञानकांड विभागः। ज्ञानकांड विभागः एव ज्ञानकांड विभागः एव मुख्यः विभागः अस्ति, येन मोक्ष प्राप्तिः अस्ति। अन्ये भागाः अपि, अर्थात उपासना भागः अथवा कर्मकांड विभागः अपि अन्ततो गत्वा
मुक्तिज्ञानमेव सूचयन्ति, परन्तु ते वाया वाया कुर्वन्ति, साक्षात् न कुर्वन्ति। यतः कर्मकाण्डद्वारा कर्मद्वारा निष्काम कर्मभिः अंतःकरणस्य शुद्धिः, अंतःकरणस्य शुद्धि द्वारा उपासना द्वारा अपि भक्तिः शुद्धिः, शुद्धि अंतःकरणं शुद्धं चेत् ज्ञानम् उत्पद्यते। अतः ते भागाः अपि यद्यपि ज्ञानमेव उपदिशन्ति, वेदानां प्रतिपादन विषयः ब्रह्म एव अस्ति, परन्तु मुख्यतः उपदेशः उपनिषत्सु अस्ति। उपनिषद एव शिरः इति उच्यते। श्रुतिशिरः, श्रुतिशिरो वाक्यं, श्रुतिशिरसः वाक्यम्, अर्थात वेदान्तस्य यानि वाक्यानि सन्ति, उपनिषद वाक्यानि, तानि समाकर्ण्यतां, सम उपसर्ग पूर्वक आकर्ण्यतां, श्रूयताम् इत्यर्थः। आ अपि उपसर्ग अस्ति, श्रवणे समाकर्ण्यताम् आकर्ण्यताम्, अतः सम्यक्तया श्रोतव्यम् इत्यर्थः। अस्तु, श्रवणेन आत्मज्ञान प्राप्तिः, अतः तदर्थमेव आत्मावारे द्रष्टव्यः इति उपदेशस्य आरम्भं करोति सः। अत्र सर्वेषामपि लक्ष्यं, वाक्यानां लक्ष्यं, यद्यपि ब्रह्म प्राप्तिः अस्ति, ब्रह्म ज्ञानम् अस्ति, तथापि उपनिषद वाक्यानि यानि सन्ति तानि साक्षात् ब्रह्म ज्ञान विषये एव चर्चयन्ति। एकमत्र किञ्चित् एकः सूक्ष्मः अंशः द्रष्टव्यः अस्ति। ब्रह्म सुसूक्ष्मं तत्त्वम् अस्ति। अत्र वाक्यमपि प्रमाणम् इति उच्यते। सर्वाणि अपि प्रमाणानि इन्द्रियजन्यं यदस्ति तत्रैव कार्याय भवन्ति। अर्थात इन्द्रियातीतं यदस्ति इत्युक्ते अगोचरं यदस्ति, गोचरम् इत्युक्ते विषयः, गोचरः विषयः, इन्द्रियेभ्यः द्रष्टुं न शक्यते, ज्ञातुं न शक्यते, इन्द्रियाणां द्वारा विषयी कर्तुं न शक्यते, तदेव उच्यते इन्द्रियातीतम्, इन्द्रिय अगोचरम्। इंद्रिय अगोचरम् अस्ति ब्रह्म। सर्वाणि अपि प्रमाणानि अपि तस्यां कोटौ एव आगच्छन्ति। अर्थात यान् विषयी कर्तुं शक्नुमः, अन्यूनम् इन्द्रियद्वारा अथवा मनद्वारा बुद्धिद्वारा अवगन्तुं शक्नुमः, तस्य अर्थः अस्ति विषयी कर्तुं शक्नुमः। परमात्मा परब्रह्म तत्त्वं न तु इन्द्रियद्वारा विषयी कर्तुं शक्यते, ज्ञातुं शक्यते, न च मनद्वारा ज्ञातुं शक्यते, न च बुद्धिद्वारा ज्ञातुं शक्यते। अतः परमात्मा एतेषां सर्वेषाम् अपि परे अस्ति। तस्य अर्थः एवं नास्ति ज्ञातुम् एतानि एव उपायानि सन्ति, एतैः उपायैः यदि ज्ञातुं न शक्यते तर्हि ज्ञातुमेव न शक्यते, तथापि नास्ति। यतः परमात्मा अज्ञातं कदापि नास्ति, आत्मा कदापि अज्ञातं नास्ति, ज्ञातमस्ति, परन्तु सम्यक्तया ज्ञातं नास्ति। आत्मा इंद्रिय उपाधि सहितं, मन सहितं, बुद्धि सहितं ज्ञायते। एतस्मात् कारणात् आत्मा सम्यक्तया ज्ञातं नास्ति। यदि कश्चित् पुरुषः केशेषु वर्णं करोति, मुखे डिजाइन करोति, किमपि वर्णं करोति, चित्रणं करोति,
श्मश्रु इत्यादि तत्रापि चित्रणं करोति, शरीरे अपि वर्णलेपनं करोति, तदा किं सः मनुष्यः न ज्ञायते इति अस्ति वा? ज्ञायते। अथवा कश्चन मनुष्यः आवरणं स्थापयति, समग्र शरीरे वस्त्रावरणं स्थापयति, अंगं द्रष्टुं न शक्नुमः, परंतु सः मनुष्यः अस्ति इति ज्ञातुं शक्यते वा न शक्यते? शक्यते, परंतु स्पष्टतया ज्ञातुं न शक्यते। तद्वत् अस्माकं सर्वेषां विषये अस्ति। मम ज्ञानम् इत्युक्ते अक्षयानन्दः सरस्वती। अक्षयानन्दः कस्य नाम अस्ति? एतस्य स्वामिनः नाम अस्ति अक्षयानन्दः। अक्षयानन्दः एतस्य स्वामिनः नाम इत्युक्ते स्वामी कः? एतत् यत् शरीरमस्ति तदेव एषः स्वामी। अर्थात अक्षयानन्दः एतस्य शरीरस्य नाम अस्ति। एतद् नाम कदा आरभ्य अस्ति? यदा आरभ्य सन्यासं स्वीकृतवान्। एतस्मात् पूर्वम् अन्यत् किमपि नाम आसीत्। तदनाम कदा आरभ्य आसीत्? यदा आरभ्य जन्म प्राप्तवान्। अतः डेट ऑफ बर्थ एतस्य शरीरस्य अस्ति। शरीरस्य जन्म एव जन्मतः प्राप्तं नाम एव यस्मिन् कुले जन्म अभवत्, अतः तस्य कुलस्य नाम अपि अस्ति। कश्चन ब्राह्मणः, कश्चन क्षत्रियः, कश्चन वैश्यः। ब्राह्मणेषु कश्चन त्रिपाठी, द्विवेदी, त्रिवेदी। वेदान् जानाति न जानाति, परन्तु वेदी अस्ति। वेदं जानाति इति वेदी। एक वेदं जानाति चेत् एक वेदी नास्ति। कारणं प्राचीन काले एकं वेदं तु सर्वे जानन्ति स्म, अतः एक वेदी नास्ति। परन्तु एकतः अधिकं वेदं जानाति चेत् द्विवेदी, द्वयोः वेदयोः ज्ञाता, त्रिवेदी, चतुर्वेदी, एवं भिन्न भिन्न नामानि सन्ति कुल अनुसारं। तानि नामानि अपि तस्मिन् कुले जन्म प्राप्तं, तस्मात् कारणात् तस्य नाम जन्म तु शरीरस्य। अतः शरीरदृष्ट्या, कुलदृष्ट्या, जातिदृष्ट्या एकमेकं लेबल कस्य? आत्मनः उपरि। यः आत्मा एतस्मिन् शरीरे विद्यमानः अस्ति, तस्य आत्मनः बहुविध लेबल्स सन्ति, आवरणानि प्राप्तानि। इदानीं यदि पठने बुद्धौ चातुर्यमस्ति तदा सः बुद्धिमान्। यदि बुद्धिः न्यूना अस्ति तदा अल्पबुद्धिः, अल्पमतिः। पुनः अल्पमतिः, अल्पबुद्धिः कस्य? शरीरस्य। शरीरे विद्यमानं स्थूल शरीरे विद्यमानं सूक्ष्म शरीरं, सूक्ष्म शरीरे विद्यमानानि इंद्रियादीनि, पंचज्ञानेन्द्रियाणि, पंचकर्मेन्द्रियाणि, पंचप्राणाः, मनः, बुद्धिः सूक्ष्म शरीरान्तर्गतम्। अतः मनः, बुद्धिः, शरीरं सूक्ष्म शरीरस्येव भागः। आत्मा सूक्ष्म शरीरादपि पृथक् अस्ति। अतः वस्तुतः आत्मनः परिचयः कः? आत्मनः उपरि कति वस्त्राणि सन्ति? एकं बनियान, तस्य उपरि एकं शर्ट, तस्य उपरि एकं हाफ जैकेट, तस्य उपरि एकं फुल सामान्यं जैकेट, तस्य उपरि एकं बृहत् प्रावारकं कोट, तस्य उपरि हेट, तत् सर्वम् आत्मनः उपरि स्थापितमस्ति। अतः आत्मनः परिचयः कुत्र दृश्यते? आत्मा तु न दृश्यते एव। दृश्यते चेत् किम्? उपाधयः सन्ति। एवम् अस्माकं स्थितिः अस्ति। अतः न दृश्यते चेत् अपि अहम् अस्मि वा नास्मि?
भवन्तं कोऽपि पृच्छति भवान् अस्ति वा नास्ति, भवान् किं वदिष्यति, भवती किं वदिष्यति? अस्मि। अस्मि एव। तद्वतेव कश्चन भवतः विषये अज्ञानी भवितुमर्हति, परन्तु अहं स्वयं स्वस्य विषये अज्ञानी कथं भवितुमर्हामि? नास्मि। तथापि मम विषये पूर्णं ज्ञानं नास्ति। आत्मा गुणरहितः अस्ति, परन्तु मयि सर्वे गुणाः दृश्यन्ते। आत्मा अक्रियः अस्ति, कर्मरहितः अस्ति, अहं सर्वाणि कर्माणि करोमि। आत्मनि सुखस्य दुःखस्य आवागमनं नास्ति, स्वयं आनंद स्वरूपः अस्ति आत्मा। सदा सर्वदा सुखेव तिष्ठति, दुःखं किमिति न जानाति। उदाहरणं यथा प्रकाशः अंधकारं न जानाति। अहम् एकां कथाम् उक्तवान् आसम्। एकवारम् अंधकारः ब्रह्मणः समीपं, ब्रह्माजी समीपं गत्वा वदति, हे पितः, भवान् एव जगतः सृष्टिं कृतवान् अस्ति, सूर्यस्य निर्माणमपि भवान् कृतवान् अस्ति, मम अंधकारस्य निर्माणमपि भवान् एव कृतवान् अस्ति, भवान् एव प्रजापिता अस्ति, मम उपरि किमर्थम् अन्यायः? ब्रह्माजी पृच्छति, कथम् अन्यायः अभवत् भोः, भवान् वदतु। तदा सः वदति, प्रकाशः मम पृष्ठतः पतति, यदा यदा प्रकाशः आगच्छति मां निष्कासयति एव, मम कुत्रापि स्थानमेव न भवति। तदा ब्रह्माजी सूर्यम् आह्वयति। यदा सूर्यम् आह्वयति, अनन्तरं सूर्यः प्रणम्य पृच्छति किम् अभवत् इति। तदा ब्रह्माजी वदति, भवान् अंधकारं किमर्थं पीडयति भोः, सः अपि भवतः भ्राता एव अस्ति किल, सर्वेपि पुत्राः मम एव। तदा सूर्यः पृच्छति, कः अंधकारः, अहं तु न जानामि, मम एकः भ्राता अपि अस्ति, अहं मुखमपि न दृष्टवान् तस्य भ्रातुः। तदा ब्रह्माजी आह्वयति, कुत्र गतवान्? तदा ब्रह्मणः सिंहासनस्य अधः उपविष्टः सः वदति, अहम् अत्र अस्मि, कथं बहिरागच्छामि, अहं न शक्नोमि, कदापि न शक्यते। सूर्यस्य पुरतः अंधकारः कथं तिष्ठति? तद्वत् अंधकारः यदस्ति, यथा अंधकारः, अंधकारं वयं न जानीमः, तद्वत् आत्मा यदस्ति, आत्मनि गुण नास्ति, क्रिया नास्ति, दुःखस्य आवागमनं नास्ति। सुखम् आगच्छति गच्छति चेत् सुखस्य गमनानन्तरं दुःखम् इति पर्यायः। अतः आत्मा तु सुख स्वरूपः अस्ति, आनंद सागरः अस्ति, सच्चिदानन्दः अस्ति। एवं अस्माकं स्वरूपम् अस्ति, तथापि वयं बहु टेन्शन मध्ये भवामः। एवं स्वरूपं चेतपि टेन्शन कुतः आगतम्? एवं अस्ति चेतपि दुःखं कुतः आगतम्? एतत् सर्वमपि टेन्शन बुद्धेः विषयः अस्ति, मनसः विषयः अस्ति, दुःखानुभूतिः मनसः विषयः अस्ति। एवं यदा वयं विचारयामः, पश्यामः, तदा ज्ञायते वस्तुतः जीवने यः घटाटोपः अस्ति, सः सर्वः अपि घटाटोपः उपाधिनाम् अस्ति। उपाधि इत्युक्ते स्थूल शरीरं, सूक्ष्म शरीरं, अंतःकरणं, मन, बुद्धि इत्यादीनामेव समस्याः, मम समस्याः जाताः सन्ति। यतः अहम् एतत् सहितमेव चिन्तयामि। अहम् इत्युक्ते हेड युक्तः, उपनेत्र सहितः, शरीरे कंठः कार्यं न करोति इति दृष्ट्वा अहं तदेव चिन्तयामि। अतः यदा अहं तदेव चिन्तयामि, तदा अहं तेषामेव न्यूनतां सर्वं स्वीकृत्य तिष्ठामि। अतः मयि न्यूनताः सन्ति इति भावावेशः भवति। एतदेव ज्ञातव्यमस्ति। अन्ततो गत्वा आत्मा
सुसूक्ष्मः अस्ति। सुसूक्ष्मः आत्मा, तस्य आत्मनः ज्ञानम् इंद्रियादि द्वारा न संभवति। अतः अतीन्द्रियः अगोचरः। परंतु यद्यपि मनसा न संभवति, बुद्ध्या न संभवति, तथापि मनसा एव इदमाप्तव्यम्। यन्मनसा न मनुते इति श्रुतिः अस्ति उपनिषद्। यत् आत्मतत्त्वं मनसा न मनुते, अर्थात मन द्वारा ज्ञातुं न शक्यते, तदेव आत्मतत्त्वं मनसा एव इदमाप्तव्यम्। मन द्वारा एव ज्ञातव्यमस्ति। तदानीं कीदृशं मनः, अर्थात शुद्धान्तःकरणयुक्तं मनः, यस्मिन् हृदये रागः द्वेषः किमपि नास्ति, तादृशं मनः, रागद्वेषरहितं मनः। अतः साधना द्वारा, पुण्य कर्म द्वारा, निष्काम कर्म द्वारा मनः शुद्धं कृतमस्ति, बुद्धिः शुद्धा अस्ति, शोधिता बुद्धि अस्ति, तद्वारा एव ज्ञातुं शक्यते। अर्थात एतद्वारा वयम् उपाधयः सन्ति, ताः सर्वाः अपि दूरं कर्तुं शक्नुमः इत्यर्थः अस्ति। ज्ञानस्य सः उपायः अस्ति। सः उपायः उपनिषत्सु विद्यते। अतः यत् किमपि उपनिषत् स्वीकुर्मः तस्मिन् एतेषां पदार्थानां चर्चा अस्ति। तत्र तत्पदार्थस्य त्वं पदार्थस्य द्वयोः ऐक्यस्य एतदेव अस्ति श्रुतिशिरो वाक्यम्, अर्थात वेदांत वाक्यम उपनिषद वाक्यम इति। कदा पर्यन्तं श्रोतव्यम्? सोऽपि एकः प्रश्नः अस्ति। उपनिषत् श्रवणं कदा पर्यन्तं करणीयं? वयं तु कति दिनेभ्यः श्रवणं कुर्वन्तः स्मः, इतोपि श्लोकद्वयमेव समाप्तम् अद्य। अर्थात कदा पर्यन्तं श्रोतव्यम्? अस्तु, यदि क्षुधा अस्ति तर्हि क्षुधा निवृत्तिः कदा भवति? कति रोटिकाः खादनीयाः इति प्रश्नः। कदाचित् एकया रोटिकया अपि क्षुधा निवृत्तिः भवति, कदाचित् पञ्चरोटिकाः अपि न्यूनाः भवन्ति। अतः यथा क्षुधा निवृत्तिः उदरपूर्ति पर्यन्तं, यावत् काल पर्यन्तं उदरं पूर्णं न भवति, क्षुधा निवृत्तिः न भवति, तावत् काल पर्यन्तं भोजनं। तद्वत् मुक्ति पर्यन्तं, मोक्ष पर्यन्तं, अर्थात ब्रह्म ज्ञान पर्यन्तं, आत्मज्ञान पर्यन्तं। एकवारम् आत्मज्ञानम् अभवत्, आत्म साक्षात्कारः अभवत्, अनन्तरं साक्षात् विष्णुः अपि विघ्नम् उत्पादयितुं न शक्नोति। यदि विष्णुः अपि वदति भवान् तु मनुष्यः पामरः इति, तदा वद अरे किं मोह विष्णु, भवान् ईश्वरः अपि एवं भवान् उपहासं करोति। अर्थात तावत् ज्ञानमस्ति येन ईश्वरमपि वयं तथा वक्तुं शक्नुमः। तात्पर्यम् एषः एतदेव अस्ति यत् तावत् कालं श्रवणस्य आवश्यकता भवति। अतः अस्माकमपि किञ्चित् धैर्यम् आवश्यकम् अस्ति। शास्त्रविचारः, तत्त्वविचारः एव, शास्त्रश्रवणम् एव उपनिषत् श्रवणम् इति इदानीम् इनडायरेक्टली वक्तुं शक्नुमः। अर्थात एतानि यानि शास्त्राणि सन्ति, एतानि शास्त्राणि तत्त्वनिरूपणं कुर्वन्ति। अतः तत्त्वनिरूपणद्वारा एव
तत्त्वस्य ज्ञानं भवति, श्रवणद्वारा तत्त्वज्ञानं भवति। अतः आत्मज्ञानमेव तस्य फलमस्ति। एवं अत्र श्रुतिशिरो वाक्यं समाकर्ण्यताम् एतस्य अर्थः अभवत्। इदानीं वयं तृतीयं श्लोकं प्रति प्रविशामः। तृतीयं श्लोकं भवतां पुरतः उपस्थापयामि। भवतां हस्ते स्यात्, तथापि एकवारम् उच्चारणं करोमि। वाक्यार्थश्च विचार्यतां श्रुतिशिरः पक्षः समाश्रीयताम् दुस्तर्कात् सुविरम्यतां श्रुतिमतस्तर्कोऽनुसन्धीयताम् ब्रह्मास्मीति विभाव्यतामहरहर गर्वः परित्यज्यताम् देहे मतिरुच्यतां बुधजनैर्वादः परित्यज्यताम्। इदानीम् अन्तिम एतस्मिन् तृतीय श्लोके द्वितीय श्लोके अन्तिमं वयं श्रुतवन्तः। श्रुतिशिरो वाक्यं समाकर्ण्यताम्। यदा वाक्यानि श्रुतानि तदेव अस्ति श्रवणं। श्रवणद्वारा ज्ञान प्राप्ति भवति, परन्तु ज्ञानमपि तद् ज्ञानमपि संशययुक्तं भवति। उदाहरणं यथा यदि श्रुतिः वदति तत् त्वमसि, तत् इत्युक्ते ब्रह्म, त्वम् इत्युक्ते जीवः, तत् ब्रह्म त्वमसि। अर्थात् त्वं ब्रह्म असि। असीति क्रियापदं, क्रियापदस्य अव्यवहितेन सम्बन्धः त्वमिति पदार्थेन सह त्वमसि। तात्पर्यं किम् अभवत्? अहं ब्रह्मास्मि। तदेव अपरस्मिन् वेदे उच्यते अहं ब्रह्मास्मि। तस्यैव लक्षणम् उच्यते प्रज्ञानं ब्रह्म। तस्य ब्रह्मण एव लक्षणमस्ति। एवं चतुर्षु वेदेषु यानि महावाक्यानि उक्तानि भवन्ति तानि सर्वाणि अपि महावाक्यानि एतमेव अर्थं सूचयन्ति यत् जीवः ब्रह्म च भिन्नं नास्ति। भिन्नं नास्ति इत्युक्ते ब्रह्म एव जीवः अस्ति। अत्र ज्ञातव्यं ब्रह्म मायोपाधिकम् अस्ति। ईश्वरः मायोपाधिकं ब्रह्म एव ईश्वरः इति उच्यते। तदेव ब्रह्म यदा अविद्या उपाधिकं भवति, अविद्योपाधिकं भवति, तदा जीवः इति उच्यते।
एतस्मिन् विषये आगामी सप्ताहे अहं विस्तरेण एकवारं किञ्चित् तर्कदृष्ट्या बोधयिष्यामि। इदानीं तावान् समयः नास्ति, तद् बोधयितुं किञ्चित् समयः आवश्यकः। लक्षणद्वारा कथं ज्ञानं भवति वदामि, परन्तु सामान्यम् इदानीं वयम् अवगच्छामः यत् शास्त्राणि वदन्ति अहं ब्रह्म अस्मि इति, परन्तु मम अनुभवः भिन्नः अस्ति। ब्रह्म सर्वशक्तिमान अस्ति। ईश्वरः सर्वशक्तिमान अस्ति। जगतः निर्माणं कर्तुं सामर्थ्यम् अस्ति। मम शक्ति इत्युक्ते बहु अल्पा अस्ति, अहम् अल्पशक्तिमान्। ईश्वरः सर्वं जानाति, सर्वज्ञः अस्ति, सर्वज्ञं ब्रह्म। अहं किञ्चित् जानामि, अल्पज्ञः अस्मि, मम ज्ञानस्य एका सीमा अस्ति, मर्यादा अस्ति। ईश्वरः सर्वत्र अस्ति इति उच्यते, अहं तु सर्वत्र कथं भवामि? मया तु किञ्चित् दूरं गन्तव्यं चेत् एकं वाहनम् आवश्यकम्, तत्र गन्तुं समयः आवश्यकः, कालः आवश्यकः। अतः ईश्वरः यदि सर्वत्र अस्ति, परन्तु मम तु शरीरं यावदेव, अतः अहं तु परिच्छिन्नः। ईश्वरः सर्वव्यापकः। ईश्वरः सुख दुःखस्य अनुभवं न करोति, सर्वदा सुखी एव। अहं तु सुखं दुःखं, सुखं न्यूनं दुःखमेव अधिकम् अनुभवामि। अहं रोदनं करोमि, ईश्वरे रोदनं नास्ति। मया चिकित्सालयः प्रवेष्टव्यः, ईश्वरस्य कृते चिकित्सालयस्य आवश्यकता नास्ति, अतः तस्य कृते चिकित्सालयः अपि नास्ति। एवं कतिविधम् अन्तरं पश्यामः। एवं चेत् अहं ब्रह्म कथं भवितुम् अर्हामि इति संशयः अस्ति। अतः श्रवणेन यद्यपि आत्मज्ञानम् अभवत्, परन्तु तत् ज्ञानं संशययुक्तम् अस्ति। अतः संशय निराकरणाय मननम् आवश्यकम् अस्ति। श्रोतव्यं श्रुतिवाक्येन मन्तव्यश्चोपपत्तिभिः, मत्वा च सततं ध्येयम्। एवं शास्त्रेषु उच्यते, श्रुतिवाक्येभ्यः श्रोतव्यं, श्रवणेन आत्मज्ञानं भवति, परन्तु तस्मिन् विषये सन्देहः संशयाः तेषां निराकरणं मननेन भवति। सततं मननं करणीयम्। अनन्तरं पुनः ये विपर्ययाः सन्ति, विपर्ययान् दूरीकर्तुं निदिध्यासनस्य ध्यानस्य आवश्यकता भवति। तदा ज्ञानं दृढं भवति इति उच्यते। दृढज्ञानम् एव आत्मसाक्षात्कारार्थं भवति। तदर्थं सोपानम् उच्यते मननम्। अस्तु, इदानीं किञ्चित् एकवारं शब्दान् दृष्ट्वा अद्य समापयामः। वाक्यार्थश्च विचार्यताम्। एकं वाक्यं, श्रुतिशिरः पक्षः समाश्रियताम्। द्वितीयं वाक्यं, दुस्तर्कात् सुविरम्यताम्। तृतीयं वाक्यं, प्रतिवाक्यम् एकैका साधना अस्ति। श्रुतिमतः तर्कः अनुसन्धीयताम्। एकं, ब्रह्मास्मि इति विभाव्यताम्। एकं,
अहरहः गर्वः परित्यज्यताम् एकम देहे अहम मतिः उज्यताम् एकः बुधजनैः वादः परित्यज्यताम् इति एकं वाक्यम् वाक्यार्थः इत्युक्ते उपनिषद्वाक्यानाम् अर्थः वाक्यार्थः विचार्यतां चिन्त्यतां श्रुतिशिरः पक्षः वेदांत पक्षः समाश्रियतां सम्यक् आश्रियतां आश्रयणं करणीयम् अंगीक्रियताम् इत्यर्थः दुस्तर्कात् वृथा तर्ककरणात् सुविरम्यतां सु उपसर्ग पूर्वक विरम्यतां सर्वथा त्यज्यताम् इत्यर्थः श्रुतिमतः तर्कः श्रुतिसम्मतं तर्कः अनुसन्धीयताम् अनुसन्धानं क्रियताम् ब्रह्म अस्मि इति अहं ब्रह्मास्मि इति विभाव्यतां दृढ़तया भावनां कुरु इत्यर्थः अहरहः अहह अहह अर्थात दिनम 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 अर्थात दिवानिशम अर्थात प्रतिदिनम गर्वः अहंकारः परित्यज्यतां निक्षिप्यतां देहे शरीरे अहम मतिः अहम बुद्धिः उज्यताम् त्यज्यताम् इत्यर्थः बुधजनैः विद्वद्भिः सह वादः वादविवादः परित्यज्यतां मुच्यताम् एवं प्रतिशब्दम् अर्थः भवति एतस्मिन् विषये आगामिनि सप्ताहे वयं कुर्मः अद्य कण्ठः किञ्चित् सहायं न करोति पीडयति वक्तुं विघ्नम् उत्पादयति अतः आगामिनि सप्ताहे वयम् अग्रे विस्तृतं पश्यामः द्वयमपि पश्यामः एकं तर्कशास्त्रदृष्ट्या किञ्चित् विवेचनं कुर्मः तत्पदार्थविषये त्वं पदार्थ तत्पदार्थस्य त्वं पदार्थस्य शोधनं कुर्मः ऐक्यं कथं सम्भवति अहं ब्रह्मास्मि इति कथं शक्यते तस्मिन् विषये विचारमपि कुर्मः ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति शांति शांतिः हरिः ओम श्री गुरुभ्यो नमः हरिः ओम।